எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாலோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ तृतीयाष्टके द्वितीयोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। इच्छन्ति त्वा सोम्यासाः, सोम्यासः सखायः, सखायः सुन्वन्ति, सुन्वन्ति सोमम्, सोमम् दधाति, दधाति प्रयांसि, प्रयांसीति प्रयांसि। तितिक्षन्ते अभिशस्तिम्, अभिशस्तिम् जनानाम्, अभिशस्तिमित्यभिशस्तिम् जनानामिन्द्र, इन्द्रत्वत् त्वदाकः, आकः कश्चन च न हि प्राकेतः, प्रकेतगिति प्रकेतः। न ते दूरे दूरे पारमा परमाचित् चिद्रदांसि, रदांस्यादु आतु तु प्रजाहि याहि हरिवः, हरिवो हरिभ्याम्, हरिव इति हरिवः, हरिभ्यामिति हरिभ्याम्। स्थिराज वृष्णे वृष्णे सवाना सवाना कृता कृते मा इमा युक्ताः, युक्ता ग्रावाणः, ग्रावाणः समिधाने समिधाने अग्नौ, समिधानयते संविधाने अग्नावित्यग्नौ। इन्द्रः सुषिप्राः, सुषिप्रो मघवा, सुषिप्रजते सुषिप्राः, मघवा तरुत्रः, मघवेति मघवा तरुत्रो महाव्रातः, महाव्रातस्तु विगोर्मिः, महाव्रात इति महाव्रातः। तुविगोर्मिर्रघावान्, तुविगोर्मिर्ति तुविगोर्मिः, ऋघावानित्यघावान्। यदुग्रः उग्रोधाः धावाधितः बाधितो मर्त्येषु, मर्त्येषु क्व क्वा अद्य त्या ते वृषभ वृषभवीर्याणि, वीर्या आनीति वीर्याणि। त्वं हि हिष्म स्माच्यवयन्, च्यवयन्नच्युतानि, च्यवयन्निति च्यवयन् अच्युतान्येकाः, एको वृत्रा वृत्रा चरासि, चरासि जिघ्नामानः, जिघ्नामान इति जिघ्नामानः। तव द्यावा पृथिवी, द्यावा पृथिवी पर्वतासः, द्यावा पृथिवी इति द्यावा पृथिवी पर्वतासोऽनु अनुव्रताय, व्रताय निमिहितेव, निमिहितेव तस्थुः, निमिहितेवेति निमिहिता इव तस्थुरिति तस्थुः। उताभाये अभाये पुरुहूत पुरुहूतश्रवोभिः पुरुहूतेति पुरुहूत श्रवोभिरेकाः श्रवोभिरिति श्रवाभिः एको दृढम् दृढमावतः अवतो वृत्रः वृत्रः सन् वृत्रहेति वृत्रः सन्निति सन् इमे चेत् इमे इति इमे चिरिन्द्र इन्द्र रोदासी रोदासी अपारे रोदासी रोदासी अपारे यत् अपारे इत्यापारे यत्सङ्गृह्णाः सङ्गृह्णा माघवन् सङ्गृह्णायते सङ्गृह्णाः मघवन् काशिः मघवन्निति मघवन् काशिरित् इत्ते तयिति ते प्रसु सूते तयिन्द्र इन्द्रप्रवता प्रवता हरिभ्याम् प्रवतेति प्रवता हरिभ्याम् हरिभ्यामिति हरिभ्याम् प्रते ते वज्राः वज्रः प्रमृणन् प्रमृणन्नेतु प्रमृणन्निति प्रमृणन् एतु शत्रून् शत्रूनिति शत्रून् जहि प्रतीचः प्रतीचो अनूचः अनूचः पराचो विश्वम् विश्वम् सत्यम् सत्यम् गृह्णिः गृह्णिः विष्टम् विष्टमस्तु अस्त्वित्यस्तु यस्मै धायुः धायुरदाधाः अदाधा मर्त्याय मर्त्यायाभक्तम् अभक्तम् चित् चिद्भजते भजते गेह्यम् गेह्या अंसः स इति सः भद्रा ते त इन्द्र इन्द्रसुमतिः सुमतिर्घृताची सुमतिरिति सुमतिः घृताची सहस्रदाना सहस्रदाना पुरुहूत सहस्रदानेति सहस्रदाना पुरुहूतरातिः पुरुहूतेति पुरुहूत रातिरिति रातिः सहदानुम् पुरुहूत सहदानुमिति सहदानुम् पुरुहूत क्षियन्तम् पुरुहूतेति पुरुहूत क्षियन्तमहस्तम् अहस्तमिन्द्र इन्द्रसम् सम्पीणक् पिनक् पुनारुम् पुनारुमिति पुनारुम् अभिवृत्रम् वृत्रम् वर्धामानम् वर्धामानम् पियारुम् पियारुमपादम् अपातमिन्द्र इन्द्र तपसा तपसा जघन्थ जघन्थेति जघन्थ निसा आमनाम् सामनामीशिराम् इशिरामिन्द्र इन्द्रभूमिम् भूमिम् महीम् महीमापाराम् अपाराम् सदाने सदाने ससत्थ ससत्थेति ससत्थ अस्तभ्नाद्याम् द्याम् वृषभः वृषभो अन्तरिक्षम् अन्तरिक्षमर्षन्तु अर्षन्त्वापाः आपस्त्वया त्वयेह इह प्रसूताः प्रसूता इति प्रसूताः अलातृणो बलः बल इन्द्र इन्द्रव्रजः व्रजो गोः गोः पुरा पुरा हन्तोः हन्तोर्भयामानः भयामानो वि व्याहर आरेत्या आर सुगान् पथः सुगानिति सुगान् पथो अकृणोत् अकृणोन्निरजे निरजे गाः निरजयते निः अजे गाः प्रावन् आवन्वाणीः वाणीः पुरुहूतम् पुरुहूतम् धमन्तीः पुरुहूतमिति पुरुहूतम् धमन्तीरिति धमन्तीः एको द्वे द्वे वसुमती द्वे इति द्वे वसुमती समीची वसुमती इति वसुमती समीची इन्द्राः समीची इति सामीची इन्द्र आपप्रौ आपप्रौ पप्रौ पृथिवीम् पृथिवीमुत उत द्याम् द्यामिति द्याम् उतान्तरिक्षात् अन्तरिक्षादभि अभिनाः नः समीके समीक इषः समीक इति समीके इषो रथीः रथीः सयुताः सयुतः शूर सयुज इति सयुताः शूरवाजान् वाजानिति वाजान् दिशः सूर्याः सूर्यो न। न मीनाति मिनाति प्रतिष्ठाः प्रतिष्ठा दिवे दिवे प्रतिष्ठा इति प्रतिष्ठाः दिवे दिवे हर्यश्वप्रसूताः दिवे दिव इति दिवे दिवे हर्यश्वप्रसूता इति हर्यश्वप्रसूताः संयद् यदा नहत् आनलब्धानः अध्वान आद् आदित् इदश्वैः अश्वैर्विमोचनम् विमोचनम् कृणुते विमोचनमिति विमोचनम् कृणुते तत् तत्तु त्वस्य अस्येत्यस्य दुद्रक्षन्त उषसाः उषसो यामन् यामन्नक्तोः अक्तोर्विवस्वत्याः विवस्वत्या मही मही चित्रम् चित्रमणीकम् अनेकमित्यनेकम् विश्वे जानन्ति जानन्ति महिना महिना यत् यदागात् आगात् अगादिन्द्रस्य इन्द्रस्य कर्म कर्म सुकृता सुकृता पुरोणि सुकृतेति सुकृता पुरोणीति पुरोणि महि ज्योतिः ज्योतिर्निहितम् निहितम् वक्षणासु निहितमिति निहितम् वक्षणास्वामा आमा पक्वम् पक्वम् चरति चरति बिभ्राति बिभ्राति गौः गौरिति गौः विश्वम् स्वात्मा स्वात्मसम्भृतम् सम्भृतमुस्रियायाम् सम्भृतमिति सम्भृतम् उस्रियायाम् यत् यत्सीमिन्द्राः इन्द्रो अदाधात् अदाधात् भोजनाय भोजनायेति भोजनाय इन्द्रदृह्य दृह्य यामकोशाः यामकोशा अभूवन् यामकोशा इति यामकोशाः अभूवन् यज्ञाय यज्ञाय शिक्ष शिक्ष गृणते गृणते सखिभ्यः सखिभ्य इति सखिभ्यः दुर्मायवो दुरेवाः दुर्मायव इति दुर्मायवाः दुरेवा मर्त्या आसः दुरेवा इति दुः एवा आह मर्त्या आसो निषङ्गिनाः निषङ्गिनो रिपवाः रिपवो हन्त्वा आसः हन्त्वा आस इति हन्त्वा आसः सङ्घोषाः घोषः शृण्वे शृण्वे वमैः अवमैरमित्रैः अमित्रैर्जहि जहीनि येषु येष्वशनिम् अशनिम् तपिष्ठाम् तपिष्ठामिति तपिष्ठाम् वृश्चे इमधस्तात् अधस्ताद्वि विरुज रुजा सहस्व सहस्व जहि जहि रक्षाः रक्षो मघवन् मघवन् रन्धयस्व मघवन्निति मघवन् रन्धयस्वेति रन्धयस्व उद्वृह वृहरक्षाः रक्षः सहमूलम् सहमूलमिन्द्र सहमूलमिति सह मूलम् इन्द्रवृश्च वृश्चा मध्यम् मध्यम् प्रति प्रत्यग्रम् अग्रम् शृणीहि शृणीहीति शृणीहि आकीवातः कीवातः सरलोकम् सरलोकम् चकर्थ चकर्थ ब्रह्मद्विषे ब्रह्मद्विषे तपोषिम् ब्रह्मद्विष इति ब्रह्मद्विषे तपोषिम् हेतिम् हेतिमस्य अस्येत्यस्य स्वस्तये वाजिभिः वाजिभिश्च वाजिभिरिति वाजिभिः च प्रणेतः प्रणेतः सम् प्रणेतरिति प्रणेतः संयद् यन्महीः महीरिषाः इषा आसत्सि आसत्सि पूर्वीः आसत्सीत्यासत्सि पूर्वीरिति पूर्वीः रायो वन्ताराः वन्तारो बृहतः बृहतस्याम स्यामास्मे अस्मे अस्तु अस्मे इत्यस्मे अस्तु भगाः भगा इन्द्र इन्द्र प्रजावान् प्रजावानिति प्रजावान् आनाः नो भर भरभगम् भगहमिन्द्र इन्द्रद्युमन्तम् द्युमन्तन्ने द्युमन्तमिति द्युमन्तम् निदे ते देष्णस्य देष्णस्य धीमहि धीमहि प्ररेके प्ररेकयति प्ररेके ऊर्वरिः पप्रथे पूर्व इवेत्यूर्वः इव पप्रथे कामाः कामो अस्मे अस्मे तम् अस्मे इत्यस्मे। तवापृण आपृण। प्रण वसुपते वसुपते वसूनाम् वसुपत इति वसुपते वसूनामिति वसूनाम् इमम् कामम् कामम् मन्दय मन्दया गोभिः गोभिरश्वैः अश्वैः चन्द्रवता चन्द्रवता राधासा चन्द्रवतेति चन्द्रवता राधासा पप्रथाः पप्रथश्च चेति च स्वर्यवो मतिभिः स्वर्यवयति स्वायवाः मतिभिस्तुभ्यम् मतिभिरिति मतिभिः तुभ्यम् विप्राः विप्रा इन्द्राय इन्द्राय वाहाः वाहः कुशिकासाः कुशिकासो अक्रन् अक्रन्नित्यक्रन् आनाः नो गोत्रा गोत्रा दर्दृहि दर्दृहि गोपते गोपते गाः गोपत इति गोपते गाः समस्मभ्यम् अस्मभ्यम् सनजाः सनयो यन्तु यन्तु वाजाः वाजा इति वाजाः दिवक्षा असि असि वृषभ वृषभ सत्यशुष्मः सत्यशुष्मोऽस्मभ्यम् सत्यशुष्म इति सत्यशुष्मः अस्मभ्यम् सुमाघवन् मघवन् बोधि मघवन्निति मघवन् बोधि गोदाः गोदा इति गोदाः शुनम् हुवेम हुवेम मघवानम् मघवानमिन्द्रम् मघवानमिति मघवानम् इन्द्रामस्मिन् अस्मिन् भरे भरे नृतहमम् नृतहमम् वाजसादौ नृतहममिति नृतहमम् वाजसातामिति वाजसादौ शृण्वन्तमुग्रम् उग्रमूतये ऊतये समत्सु समत्सु घ्नन्तम् समत्सुते समत्सु घ्नन्तम् वृत्राणि वृत्राणि सञ्जितम् सञ्जितम् धनानाम् सञ्चितमिति सञ्चितम् धनानामिति धनानाम् शासद्वह्निः वह्निर्दुहितुः दुहितुर्नप्त्यम् नप्त्यम् गात् गाद्विद्वान् विद्वान् ऋतस्य ऋतस्य देधीतिम् देधीतिम् सपर्यन् सपर्यन्निति सपर्यन् पिता यत्र यत्र दुहितुः दुहितुः सेकम् सेकमृञ्जन् ऋञ्जन् सं शग्म्येन शग्म्येन मनसा मनसा दधन्वे दधन्व इति दधन्वे न जामये जामये तान्वाः तान्वो रिक्थम् रिक्थमारैक्चकार अरेगित्यारैक् चकार गर्भम् गर्भम् सनितुः सनितुर्निधानम् निधानमिति निधानम् यदि मातराः मातरो जनयन्त जनयन्त वह्निम् वह्निमन्यः अन्यः कर्ता कर्ता सुकृतोः सुकृतोरन्यः सुकृतोरिति सुकृतोः अन्यरुन्धन् रुन्धन्नित्यरुन्धन् अग्निर्जज्ञे जज्ञे जुह्वा जुह्वा रेजमानः रेजमानो महः महस्पुत्रान् पुत्रान् अरुषस्य अरुषस्य प्रयक्षे प्रयक्षयति प्रयक्षे महान् गर्भः गर्भो महि मह्याजातम् आजातम् जातमे एषाम् एषाम् मही मही प्रवृत् प्रवृद्धर्यश्वस्य प्रवृदिति प्रवृत् हर्यश्वस्य यज्ञैः हर्यश्वस्येति हरि अश्वस्य यज्ञैरिति यज्ञैः अभिजैत्रीः जैत्रेरसदन्त असदन्त स्पृधानम् स्पृधानम् महि महि ज्योतिः ज्योतिस्तमासः तमासो निः निरजानन् अजानन्नित्याजानन् तञ्जानतीः जानतीः प्रति प्रत्युत् उदा आयन् आयन्नुषासाः उषासः पतिः उषस इत्युषसाः पतिर्गवाम् गवामभवत् अभवदेकाः एक इन्द्राः इन्द्र इति इन्द्राः वीलौ सतीः सतीरभि अभिधीराः धीरा अतृन्दन् अतृन्दन् प्राचा प्राचा हिन्वन् अहिन्वन् मनसा मनसा सप्त सप्त विप्राः विप्रा इति विप्राः विश्वामविन्दन्। अविन्दन् पथ्या ऋतस्य प्रजानन्निति प्रजानन् इत्ता ता नमसा विवेश आविवेश विवेशेति विवेश विदद्यति यदि सरमा रुग्णमद्रेः अद्रेर्महि महि पाथः पूर्व्यम् सध्यक् कः करितिः कः अग्रम् नयत् सुपदी सुपद्यक्षाराणाम् सुपदीति सुपदी अक्षाराणामर्चा अर्चा रवम् प्रथमा जानती गादिति गात् अगच्छतु विप्रतमः ओङ्गित्यों विप्रतमः सखीयन् विप्रतम इति विप्रतमः सखीयन्नसो ओदयत् सखीयन्निति सखीयन् असो ओदयत् सुकृते गर्भम् सुकृत इति सुकृते गर्भमद्रेः अद्रिरित्यद्रेः ससानमर्याः मर्यो युवाभिर्मखस्यन् युवाभिरिति युवाभिः मखस्यन्नथ अथा अभवत् अभवदङ्गीराः अङ्गीराः सद्यो अर्चन्नित्यर्चन् सतः सहतः प्रतिमानम् सतः सतगिति सतः सहतः प्रतिमानम् पुरोभूः प्रतिपादपिति प्रतिमानम् पुरोभूर्विश्वा पुरोभूरिति पुरः भूः विश्वा वेद वेदरिमा जनिमा हन्ति शुष्णमिति शुष्णम् प्रणाः नो दिवः पदवीः पदवीर्गव्युः पदवीरिति पदवीः गव्युरर्चन् सखा सखीन् सखीन्द्रमुञ्चत् अमुञ्चन्निः निरपद्यात् अपद्यादित्यापद्यात् निगव्यता मनसा सेदुरर्कैः अर्कैः कृण्वानासो अमृतत्वाय गातुम् अमृतत्वायेत्यामृतत्वाय गातुमिति गातुम् इदञ्चेत् चिन्नो सततं भूरि भूर्येषाम् येषाम् येन मासाहन् असीशासन् ऋतेन असीशासन्नित्यसीशासन् ऋतेनेत्युतेन सम्पश्यमाना अमदन् सम्पश्यमाना इति सम्पश्यमानाः अमदन्नभि अभिस्वम् स्वम् पयः प्रत्नस्य रेतासो दुघानाः दुघाना इति दुघानाः विरोदासी रोदासी अतपत् रोदासी इति रोदासी अतपद्घोषाः घोषा येषाम् जाते निष्ठामदाधुः निष्ठामिति निष्ठाम् अदाधुर्गोषु गोषु वीरानिति वीरान् स जातेभिः जातेभिर्वृत्रः वृत्रः सः वृत्रहेति वृत्रः सेत् इदो हव्यैः ओङ्गित्यो हव्यैरुत् उरुसृजा उसृजा असृजत् असृजतिन्द्राः इन्द्रो अर्कैः अर्कैरित्यर्कैः उरोच्यस्मै अस्मै घृतवत् घृतवद्भरन्ति घृतवदति घृतवत् भरन्ति मधु स्वात्मा दुदुहे जेन्या गौः गौरिति गौः पित्रे चित् चिच्चक्रुः चक्रुः सदनं समस्मै अस्मै महि त्विषीमत् त्विषीमत् सुकृताः त्विषीमत् सुकृतो वि सुकृत इति सुकृताः विः हि ख्यन्निति ख्यन् विष्कभ्नन्तस्कम्भानेन विस्कभ्नन्त इति विस्कभ्नन्ताः स्कम्भानेन जनित्री आसीनाः जनित्रे इति जनित्रे आसीना ऊर्ध्वम् रभसम् विमिन्वन्। विन्वन्निति विन्वन् महीयते यदे धिषणा शिश्नथे धात् सद्यो वृथम् विभ्वम् सद्यो वृथमिति सद्यः वृथम् विभ्वा अम्रोदस्योः विभ्वा अमिते विभ्वम् रोदस्योरुतिरोदस्योः गिरो यस्मिन्ननवद्याः अनवद्याः समीचीर्विश्वाः समीचीरिति सामीचीः विश्वा इन्द्राय तवीषीः तवीषीरनुक्ताः अनुक्ता इत्यनुक्ताः मह्याते आते ते सख्यम् वश्मि शक्तिरावृत्रघ्ने वृत्रघ्ने नियुताः वृत्रघ्नयते वृत्राघ्ने नियुतो यन्ति नियुतयते नियुताः यन्ति पूर्वीर्ति पूर्वीः महि स्तोत्रमवाह अव आगन्म सूरेरस्माकम् सुमाघवन् मघवन् बोधि मघवन्निति मघवन् बोधि गोपा इति गोपाः महि क्षेत्रम् पुरुश्चन्द्रम् विविद्वानात् आदित् यत्सखिभ्यः सखिभ्यश्चरथम् सखिभ्य इति सखिभ्यः चरथम् समैरत् ऐरदित्यैरत् इन्द्रो नृभिरजनत् नृभिरिति नृभिः अजनद्दीद्यानः साकम् सूर्यमुषसम् गातुमग्निम् अग्निमित्यग्निम् अपश्चित् चिदेशः एष विभ्वाः ओदमोनाः विभ्वा अयते विभ्वाः दमोनाः प्रसध्रीचीः सध्रीचीरसृजत् असृजद्विश्वश्चन्द्राः विश्वचन्द्रा इति विश्वचन्द्राः मध्वः पुनानाः कविभिः पवित्रैः कविभिरिति कविभिः पवित्रैर्द्युभिः द्युभिर्हिन्वन्ति द्युभिरिति द्युभिः हिन्वन्त्यक्तुभिः अक्तुभिर्धनुत्रीः अक्तुभिरित्यक्तुभिः धनुत्रीरिति धनुत्रीः अनो कृष्णे वसुधिति कृष्णे इति कृष्णे वसुधिति जिहाते वसुधिति इति वसुधिति जिहाते उभे जिहाते इति जिहाते उभे सूर्यस्य उभे यत्युभे सूर्यस्य मंहना यदत्रे इति यदत्रे पर्यत् यत्ते ते महिमानम् वृजध्यै सखा आय इन्द्र काम्या ऋजिप्याः ऋजिप्यारित्रऋप्याः पतिर्भव वृत्रहन् सूनुतानाम् वृत्रहन्निति वृत्रहन् सूनुतानाम् गिराम् विश्वायोः विश्वायुर्वृषभः विश्वायुरिति विश्वा आयुः वृषभोपायोधाः वयोधा इति वयः धाः आनो आगहि सख्येभिः शिवेभिर्महान् महीभिरूतिभिः सपर्यन् तमङ्गिरस्वत् अङ्गिरस्वन्नमासा नमासा सपर्यन्नव्यम् नव्यम् कृणोमि सन्न्यासे पुराजामिति पुराजाम् द्रुहो विया आहि याहि बहुला अदेभिः स्वाहा स्वश्च स्वा अरिति स्वाहा च नः नो मघवन् सातये मघवन्निति मघवन् सातये धाः धा इति धाः मिहः पावकाः प्रताता अभूवन् प्रताता इति प्रताताः अभूवन् स्वस्ति नः पिबृहि पारमा आसामित्या आसाम् इन्द्र त्वं रथिरः पाहि नः। नो रिषो मक्षो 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 गृणिः मक्षु मक्ष्विते मक्षो मक्षो गृणिः गोजिताः गोजितो नः गोजित इति गोजिताः नयतेनः अदेदिष्टवृत्रः वृत्रः गोपातिः वृत्रहेते वृत्राः गोपातिर्गाः गोपातिरिति गोपातिः गा अन्तः अन्तः कृष्णान् अन्तरित्यन्तः कृष्णान् अरुषैः अरुषैर्धामाभिः धामाभिर्गात् धामाभिरिति धामाभिः गादिति गात् प्रसूनृता आह सूनृता आदिशमा आनः दिशमा आन ऋतेन ऋतेन दुराः दुरश्च च विश्वा आह विश्वा अवृणोत् अवृणोदप अपस्वाह स्वा इति स्वाहा शुनंहोपेम मघवा आनमिन्द्रामस्मिन् भरे नतामं वाचः सातौ शृण्वन्तामुग्रमूतये एतमत्स्वध्वन्तम् वृत्राणि सञ्चितं धरा आहताम् इन्द्र सोमम् सोमम् सोमपते सोमपते पिब सोमपत इति सोमपते पिबेमम् इमं माध्यन्दिनं सवहनं चारु चारु यत् यत्ते तजिति ते प्रपृथ्या शिप्रे प्रपृथ्येति प्रपृथ्या शिप्रे मघवन् शिप्रे इति शिप्रे मघवन् ऋजीषिन् मघवन्निति मघवन् ऋजीषिन् विमुच्या हरि विमुच्येते विमुच्य हरि इह हरि इति हरि इह मादयस्व मादयस्वेति मादयस्व गवा आशिरं मन्थिरम् गवा आशिरमिति गो आशिरम् मन्थिरामिन्द्र इन्द्रशुक्रम् शुक्रम् पिब पिबा सोमम् सोमम् प्ररिमा प्ररिमा ते मदा आय मदायेति मदा आय ब्रह्मकृता मारुतेन ब्रह्मकृतेति ब्रह्मकृता मारुतेन गणेन गणेन सजोषा आह सजोषा आरुद्रैः सजोषा इति सजोषा आह रुद्रैस्त्रिपदे त्रिपदा वृषस्व आवृषस्व वृषस्वेति वृषस्व ये ते शुष्मम् शुष्मं ये तवीषीमवर्धन् अवर्धन्नर्चन्तः अर्चन्त इन्द्र इन्द्रमरुताः मरुतस्ते त ओजाः ओज इत्योजाः माध्यन्दिने सवाने वज्रहस्त वज्रहस्त पिब वज्रहस्तेति वज्रहस्त पिब आरुद्रेभिः रुद्रेभिः सगानः सकहनः सुषिप्र सगान इति सगानः सुषिप्रेति सुषिप्र तयित् इन्नो वस्य अस्य मधोमत् मधोमद्विविप्रे मधोमदिति मधोमत् विविप्र इन्द्रस्य शर्धाः शर्धो मरुताः मरुतो ये य आसन् आसन्नित्यासन् येभिर्वृत्रस्य वृत्रस्य एषितः इषितो विवेद विवेद अमर्मणाः अमर्मणो मन्यमानस्य मर्म मर्मेति मर्म मनुष्वदिन्द्र इन्द्र सवानं जुषानः पिब सोमम् शश्वाते वीर्या आय वीर्या आयेति वीर्या आय स आववृत्स्व ववृत्स्व हर्यश्व यज्ञैः हर्यश्वेति हरि अश्व यज्ञैः सारण्युभिः सरण्युभिरवः सरण्युभिरिति सरण्युभिः अपो अर्णा सिसर्षीति सिसर्षि त्वमपः अपो यद्ध वृत्रम् जघन्वान् अत्याम् इव अत्यानिवेत्यत्यान् इव प्रासृजः असृजः सर्तवै सर्तवाजौ आजावित्याजौ शया आहतमिन्द्र इन्द्र चरत वधेन वव्रिवांसम् परि वव्रिवांसमिति वव्रिवांसम् परि देवीः देवीरदे एवम् अदे एवमित्यदे एवम् यजा आमयिते इन्नमासा नमासा वृद्धमिन्द्रम् इन्द्रम् बृहन्तम् बृहन्तामृष्वम् ऋष्वमजरम्। अधरं युवानम् युवानमिति युवानम् यस्य प्रिये प्रिये ममतुः प्रिये इति प्रिये ममतुर्यज्ञस्य यज्ञस्य न रोदासी रोदासी महिमानम् रोदासी इति रोदासी महिमानम् ममाते इति ममाते इन्द्रस्य कर्म सुकृता सुकृता पुरूणि सुकृतेति सुकृता पुरूणि व्रतानि देवाः देवान् न मिनन्ति मिनन्ति विश्वे विश्व इति विश्वे दाधारयः यः पृथिवीं द्यामुत उतेमाम् इमाम् जजान सूर्यम् सूर्यामुषसम् उषसम् सुतंसा आह सुतंसा इति सुतंसा आह अद्रोघ सत्यम् सत्यम् तव तत् तन्माहित्वम् महित्वम् सद्यः महित्वमिति महित्वम् सद्यो यज्जातः जातो अपीबः अपीबोह सोमम् सोममिति सोमम् न द्यावाः द्यावाः इन्द्र तपसाः तपसस्ते त ओजाः ओजो नाह अहा न मासा आह मासा शरदाः शरदो वरन्त वरन्तेति वरन्त त्वं सद्यः सद्यो अपिबः अपिबो जातः जात इन्द्र मदा आय सोमम् सोमम् परमे व्योमन्निति व्योमन् यद्धा हद्या वा पृथिवी आविवेशीः द्या वा पृथिवी इति द्या वा पृथिवी आविवेशीः अविवेशीरथ अथ अभवः पूर्व्यः कारुधा आजा इति कारुधा आजाः अहिम् परिषजा आहनम् परिषजा आनवर्णाः परिषजा आनमिति परिषजा आनम् अर्णा ओजाजवा आनम् तुविजाता तुविजातेति तुविजाता तव्यानिति तव्यान् न ते महित्वम् महित्वमनो महित्वमिति महित्वम् अनुभूत् भूतथ अथ द्यौर्यत् यदन्यया अन्यया स्फिग्या आक्षाम् क्षामवस्थाः अवस्था इत्यवस्थाः यज्ञो हि ते इन्द्रवर्धानः वर्धानो भूदुत उत प्रियः सुतसोमः सुतसोमो मियेधाः सुतसोम इति सुतसोमः मियेधयति मियेधाः यज्ञेन यज्ञमहव अवयज्ञयाः यज्ञयः सन् यज्ञः यज्ञस्ते ते वज्रम् वज्रामहिहत्ये अहिहत्या आवत् अहिहत्यजत्याहिहत्ये आवदित्या अहवत् यज्ञेनेन्द्रम् इन्द्रमवास अवसा चक्रे आचक्रे चक्रे अर्वागैनम् ऐनम् एनम् सुम्नाय नव्यासे ववृत्यामिति ववृत्याम् यस्तोमेभिः स्तोमेभिर्वावृधे पूर्व्येभिः ववृधयते ववृधे पूर्व्येभिर्यः यो मध्यमेभिः मध्यमेभिरुत उत नूतनेभिः नूतनेभिरिति नूतनेभिः विवेशयत् यन्मा धिषणा जजान स्तवै पुरा पार्यात् पार्यादिन्द्रम् इन्द्रमह्नाः अह्न इत्यह्नाः अह्नासो यत्र पीपरहत् पीपरद्यथा यथा अह्नः नो नावेव यान्तम् नावेवेति नावा इव यान्तमुभये उभये हवन्त इति हवन्ते आपूर्णो अस्य आपूर्णयत्या पूर्णः अस्य कलशाः हरः स्वाहा स्वाहा सेक्ते एव कोशम् सेक्ते वेति सेक्ता इव कोशम् सिसिचे पिबध्यै। पिबध्या इति पिबध्यै समप्रियाः। ॐ प्रिया आववृत्रन् आववृत्रन् मदाय प्रदक्षिणित् प्रदक्षिणिदभि प्रदक्षिणिदिति प्रदक्षिणित् अभि सोमासः सोमास इन्द्रम् इन्द्रमितीन्द्रम् नत्वा त्वा गभीरः पुरुहूत पुरुहूत सिन्धोः पुरुहूतेति पुरुहूत सिन्धुर्न नाद्राजः अद्राजः परिशन्ताः सन्तोः परन्तेति परन्त इच्छा सखिभ्यः सखिभ्य इषितः सखिभ्य इति सखिभ्यः इषितो यत् यदिन्द्र इन्द्रा दृढम् आदृढम् दृढम् चेत् चिदरोजः अरोजो गव्यम् गव्यमूर्वम् पूर्वमित्यूर्वम् शृणुं मघवानविन्द्रामस्मिन् भरे ददावम् वाजः सातु शृण्वन्तमुग्रमूतये समत्सद्भन्तम् वृत्राणि सञ्चितम् धनानाम् प्रपर्वतानाम् पर्वतानामुशति उशति उपस्थात् उशति इत्युशति उपस्थादश्वे इव उपस्थादित्युपस्थात् अश्वे इव विशीते अश्वे इवेत्यश्वे इव विशीते हासहमाने विसीते इति विसीते हासहमाने इति हासहमाने गावे एव शुभ्रे गावे वेति गावाः इव शुभ्रे मातरा शुभ्रे इति शुभ्रे मातरा रिहाने रिहाने विपाट रिहाने इति रिहाने विपाच्छुदुद्रे श्विपालिति विपाट शुदुद्रे पयसा जपेते जपेते इति जपेते। इन्द्रे एषिते प्रसवम् इन्द्रे एषिते इति इन्द्र इषिते प्रसवम् भिक्षामाने प्रसवमिति प्रसवम् भिक्षामाने अच्छा भिक्षामाने इति भिक्षामाने अच्छा समुद्रम् समुद्रम् रथ्ये एव याथः रथ्ये एवेति रथ्या इव याथ इति याथः समाराने ऊर्मिभिः समाराने इति सम् आराने ऊर्मिभिः पिन्वहमाने ऊर्मिभिरित्यूर्मिभिः पिन्वामाने अन्या पिन्वामाने इति पिन्वहमाने अन्या वामन्याम् अन्यामपि अप्येति एति शुभ्रे शुभ्रे इति शुभ्रे अच्छा सिन्धुम् सिन्धुम् मातृतः मामयासम् मातृतः मामिति मातृतः माम् अयासम् विपाशम् विपाशमुर्वीम् विपाशमिति विपाशम् उर्वीम् सुभगाम् सुभगामगन्म सुभगामिति सुभगाम् अगन्मेत्यः गन्म वत्समेव मातरा वत्समिवेति वत्सम् इव मातरा संरिहाने संरिहाणे समानम् संरिहाने इति संरिहाने समानं योनिम् योनिमनो अनु सञ्चरन्ति सञ्चरन्ति इति संचरन्ति येना वयम् वयम् पयसा पिन्वहमानाः पिन्वामाना अनु योनिम् योनिम् देवकृतम् देवकृतम् चरन्तीः देवकृतमिति देवकृतम् चरन्तीरिति चरन्तीः न वर्तावे प्रसवः प्रसवः सर्गारक्तः प्रसवयति प्रसवः सर्गारक्तः किंयुः सर्गारक्त इति सर्गरक्तः किंयुर्विप्राः किंयुरिति किंयुः विप्रो नद्याः नद्यो जोहवीति जोहवीतीति जोहवीति प्रमद्धं मे वचसे सोम्याय ऋतावरीः ऋतावरीरुप ऋतावरीरित्ऋतवरीः उपामुहूर्तम् मुहूर्तमेवैः एवैरित्येवैः प्रसिन्धुम् सिन्धुमच्छ अच्छा बृहते बृहते वा नीशा नीशावस्युः अवस्युरह्वे अह्वे कुशिकस्य सूनुः सूनुरिति सूनुः इन्द्रो अस्मान् अस्मान् अरदद्वज्राबाहुः वज्राबाहुरप वज्राबाहुरिति वज्रबाहुः अपाहन् अहन् वृत्रम् वृत्रम् पारधिम् परिधिम् नदीनाम् परिधिमिति परिधिम् नदीनामिति नदीनाम् देवो अनयत् अनयत् सविता सविता सुपानिः सुपानिस्तस्य। सुपानिरते सुपानिः तस्य वयम् प्रसवे या आवः प्रसवयति प्रसवे याम उर्वीरित्युर्वीः प्रवाच्यम् शश्वधा प्रवाच्यमिति प्रवाच्यम् शश्वधा वीर्यम् वीर्या अन्वत् तदिन्द्रस्य इन्द्रस्य कर्म यत् यदहिम् अहिम् विवृश्चत् विवृश्चत् वज्रेण परिषदो जघान परिसरजते परिषदाः जघानायन् आजन्नापाः आपोयानम् यानमिच्छमानाः इच्छमाना इति इच्छमानाः एतद्वचाः वचो जनितः जनितर्मा मापि अपि मृष्ठाः आयत् यत्ते ते घोषानुत्तारा उत्तारा युगानि उत्तरेत्तरोत्तारा युगानीति युगानि मुख्येषु कारो प्रति कारो इति कारो प्रतीनः नो जुषस्व मानाः नोहनि निकाः कः पुरुषत्रा करितिः कः पुरुषत्रा नमाः पुरुषत्रेति पुरुषात्रा नमस्ते तजितिः ते ओषु ओ इत्यो सुस्वासारः सुसारः कारवे शृणोत ययौ वाह वो दूरादनासा अनासा रथेनेति रथेन निषु सूनः मध्वम् भवाता सुपारा अधो अक्षाः सुपारा इति सुपाराः अधो अक्षाः सिन्धवः अधो अक्षा इत्यादः अक्षाः सिन्धवः श्रोत्याभिरिति श्रोत्याभिः ते कारो शृणवाम कारो इति कारो शृणवामा वचांसि यजाथ दूरादनासा अनासा रथेनेति रथेन ते नंसै पीप्यानेव योषा पीप्यानेवेति पीप्याना इव योषा मर्या आयेव कन्या मर्या आयेवेति मर्या आय इव कन्या शश्वतै ते तगिति ते यदङ्ग अङ्गत्वा त्वा भरताः सन्तरे एजुर्गव्यन् सन्तरे एजरिति सन्तरे एजुः गव्यन् ग्रावा इषितः इन्द्राजूत इति इन्द्रजूतः हर्षादः अह प्रसवः सर्गारक्तः प्रसवयति प्रसवः सर्गारक्त आवाह सर्गारक्त इति सर्गरक्तः आवाह वो वृणे सुमतिं यज्ञया आदा सुमतिमिति सुमतिं यज्ञया आदाविति यज्ञया आदा अतः आरुषुर्भरताः भरता गव्यवः समभक्त अभक्त विप्राः विप्रः सुमतिं नदीनाम् सुमतिमिति सुमतिं नदीनामिति नदीनाम् प्रविन्वध्वम् इषयन्तीः सुराधाः आवक्षणाः सुराधा इति सुराधाः आवक्षणाः वक्षणाः प्रणध्वम् यात शीफमिति शीफम् उद्वाह व ऊर्मिः शम्याः हन्त्वापाः आपो योक्त्राणि मुञ्चतेति मुञ्चत मादुष्कृतो अदुष्कृतौ व्येनसा अदुष्कृतावित्यदोः कृतो व्येनसाघ्न्यौ व्येनसेति व्येनसा अघ्न्यौ शूनमारहताम् अरतामित्यारताम् इन्द्रः पूर्भिदातिरत् पूर्भिदिति पोर्भित् आतीरत् अतिरद्दासम् दासामर्कैः अर्कैर्विरद्वासुः विरद्वासुर्विजयमानः विरद्वासुर्वे विरद्वासुः दयामानो वि शत्रून् शत्रून् ब्रह्मादूतस्तन्वा ब्रह्मादूत इति ब्रह्मदूतः तन्वा वावृधानः वावृधानो भूरिदात्रः ववृधानचिते ववृधानः। भूरिदात्र आपृहनत् भूरिदात्र इति भूरिदात्रः आपृहनत् अवृणत् रोदासी रोदासी उभे रोदासी इति रोदासी उभे इत्युभे मुखस्य ते तपिषस्य प्रज्योतिम् ज्योतिमियर्मि यर्मि वाचम् वाचमृता आय अमृता आय भूषण् भूषण्डिति भूषण् इन्द्र क्षितीनाम् क्षितीनामासि असि मानुषीणाम् मानुषीणाम् विशाम् विशाम् दैवीनाम् दैवीनामुत उत पूर्वया वा पूर्वयावेति पूर्वया वा इन्द्रो वृत्रम् वृत्रमावृणोत् अवृणोच्छर्धानीतिः श्रद्धानीतिः श्रद्धानीतिरिति प्रमाजिना माजिना आममिनात् अमिनात् वर्पाणीतिः वर्पाणीतिरिति वर्पणीतिः अहं व्यंसमुषधाक् व्यंसमिति व्यंसम् उषधक् वनेष्वाभिः आविर्धेनाः धेना अकृणोत् अकृणोद्राम्याणाम् राम्याणामिति राम्याणाम् इन्द्रस्वर्षाः स्वर्षा जनयन् स्वस्सा इति स्वस्साः जनयन्नः आनि अह आनि जिगाय जिगायोषिग्भिः उषिग्भिः प्रदानाः उषिग्भिरित्युषिग्भिः प्रदाना अभिष्टिः अभिष्टिरित्यभिष्टिः प्रारोचयत् अरोचयन् मनावे मनावे केतुम् केतुमह्ना अन्नामविन्दत् अविन्दज्योतिः ज्योतिर्बृहते बृहते रणाय रणायेति रणाय इन्द्रस्तुराः तुरो बर्हणाः बर्हणा आविवेश आविवेश विवेश नृपत् नृपद्दधानः नृपदते नृपत् दधानो नर्या नर्या पुरोणि पुरोणीति पुरोणि अचेतयद्धियाः धिया इमाः इमा जरित्रे जरित्रे प्रेमम् इमम् वर्णम् वर्णमतिरत् अतिरच्छुक्रम् शुक्रमा आसाम् आसामित्या आसाम् महो महानि महानिः परयन्ति परयन्तस्य अस्येन्द्रस्य इन्द्रस्य कर्म कर्म सुकृता सुकृता पुरोणि सुकृतेति सुकृता पुरोणीति पुरोणि वृजनेन वृजनान् वृजितान् सम्पिपेश पिपेश मायाभिः मायाभिर्दस्योन् दस्योऽग्रभिभूत्योजाः अभिभूत्योजायित्यभिभूति ओजाः युधेन्द्राः इन्द्रो मह्ना मह्ना वरीवः वरीवश्चकार चकार देवेभ्यः देवेभ्यः सत्पातिः सत्पातिश्चर्षणिप्राः सत्पातिरिति सत्पातिः चर्षणिप्रा इति चर्षणिप्राः युवस्वातः सदाने सदाने अस्य अस्य तानि तानि विप्राः विप्राः वृक्षेभिः वृक्षेभिः कवजाः कवजो गृह्णन्ति गृह्णन्ति ते गृह्णन्ति सत्रासाहं वरेण्यं सत्रासहमिति सत्रासहं वरेण्यं सहोतां सहोतां सातवांसं सहोतामिति सहतां सतवांसं स्वाहा सतवांसमिति सतवांसं स्वारपः अपश्च च देवीः देवीरिति देवीः सुतानयः यः पृथिवीं पृथिवीं द्यां द्यामुत उतेमाम् इमामिन्द्रम् इन्द्रम् मदन्ति मदन्त्यनो अणुधीराणासः धीराणास इति धीराणासः ससानात्यान् अत्यान् उत उत सूर्यम् सूर्यम् ससान ससानेन्द्राः इन्द्रः ससान ससान पुरुभोजासम् पुरुभोजासम् गाम् पुरुभोजासमिति पुरुभोजासम् गामिति गाम् हिरण्यजामुत उत भोगम् भोगम् ससान ससान हत्वी हत्वी दस्योन् दस्योन् प्रार्यम् आर्यम् वर्णम् वर्णमावत् आवदित्या आवत् इन्द्र ओषाधीः ओषाधीरसनोत् असनोदः आनि अह आनि वनस्पतीन् वनस्पतीङ्ग्रसनोत् असनोदन्तरिक्षम् अन्तरिक्षमित्यन्तरिक्षम् विभेदा बलम् बलम् नो नुदे नुदे विवाचः विवाचोऽथ विवाचयति विवाचः। अथा अभवत् अभवद्दमिता दमिताभिक्रातूनाम् अभिक्रातूनामित्यभिक्रातूनाम् सुनंहूपे मघवा आनमिन्द्रामस्मिन् भरे नृतामं वाचः सातु शृण्वन्तामग्रबोधजे समत्स्वघ्नन्तम् वृत्राणि सञ्चितन्धनाहनाम् तिष्ठा हरी हरी रथे हरी इति हरी रथ आयुज्यमाना आयुज्यमाना युज्यमाना याहि याहि वायुः वायुर्न न नियुताः नियुतो नः नियुतयुते नियुताः नो अच्छा अच्छेत्यच्छ विभास्यन्धाः अन्धो अभिसृष्टः अभिदृष्टो अस्मे अभिदृष्टयत्यभिसृष्टः अस्मे इन्द्र अस्मे इत्यस्मे इन्द्र स्वाहा स्वाहा ररिमा ररिमा ते ते मदा अहजा मदाजेति मदा आज उपा अजिरा अजिरा पुरुहूताय पुरुहूताय सप्ती पुरुहूताजेते पुरुहूताय सप्ती हरी सप्ती इति सप्ती हरी रथस्य हरी इति हरी रथस्य धूर्षु धूर्ष्वायो नज्मे धूर्ष्विति धूर्ष्व आयो नज्मे जिनज्मेति हि जिनज्मे द्रवद्यथा यथा सम्भृतम् सम्भृतम् विश्वतः सम्भृतमिति सम्भृतम् विश्वतश्चित् चिदुप उपेमम् इमं यज्ञम् यज्ञमावाहातः आवाहातः वहात इन्द्रम् इन्द्रमितीन्द्रम् उपो नयस्व उपो इत्युपोः नयस्व वृषाणा वृषाणा तपुष्प तपुष्पोत तपुःपेति तपुः पा उते इमव अव त्वं वृषभ वृषभ स्वधावः स्वधावयति स्वधावः रसे एतामश्वा अश्वामि विमुच मुचेह इह शोणा शोणा दिवे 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 सदृशीः दिवे दिवयते दिवे दिवे सदृशीरद्धि सदृशीरिति सदृशीः अद्धिधानाः धाना इति धानाः ब्रह्मणा ते ब्रह्मयुधा ब्रह्मयुधा अहजरज्मि ब्रह्मयुधेति ब्रह्मयुधा युरज्मि हरि हरि सखाय हरि इति हरि सखाय सधमादे सधमाद आशु सधमाद इति सधमादे आशु इत्याशु स्थिरं रथं रथं सुखं सुखमिन्द्र सुखमिति सुखम् इन्द्राधितिष्ठन् अधितिष्ठन् प्रजानन् अधितिष्ठन्नित्याधितिष्ठन् प्रजानन् विद्वान् उपयाहि सोमम् माते ते हरि हरि वृषाणा हरि इति हरि वृषाणा वीतपृष्ठा वीतपृष्ठानि वीतपृष्ठेति वीतपृष्ठा निरीरमण्यजमानासो अन्ये अत्याया आहि शश्वातः अत्यायाहीत्यादि आया आहि शश्वातो वयम् वयं ते तेरम् अरम् सुतेभिः करवाम करवाम सोमैः सोमैरिति सोमैः तवायम् अयम् सोमाः सोमस्त्वम् त्वमेहि एहि इह्यर्वाङ् अर्वाङ् शश्वत्तमम् शश्वत्तमम् सुमना आह शश्वत्तममिति शश्वततमम् सुमना अस्य सुमना इति सुमना आह अस्य पाहि पाहीति पाहि अस्मिन् यज्ञे यज्ञे बर्हिषि बर्हिष्यानिषद्य आनिषद्य निषद्य आदधिष्व निसद्येति निसद्य दधिष्वेमम् इमम् जठरे जठर इन्दुम् इन्दुमिन्द्र इन्द्रेति इन्द्र स्त्रीर्नन्ते ते बर्हिः बर्हिः सुतः सुत इन्द्र इन्द्र सोमाः सोमः कृताः कृता धानाः धाना अत्र हवे अत्र हवेते ते हरिभ्याम् हरिभ्यामिति हरिभ्याम् ततो ओकसे पुरुषाकाय ततो ओकस इति तत् ओकसे पुरुषाकाय वृष्णे पुरुषाकायेति पुरुषाकाय वृष्णे मरुत्वहते तुभ्यम् तुभ्यम् राता राता हवींषि हवींषीति हवींषि इमन्नराः नरः पर्वाताः पर्वातास्तुभ्यम् तुभ्यमापाः आपः समिन्द्र इन्द्रगोभिः गोभिर्मधुमन्तम्। मधुमन्तमक्रन् मधुमन्तमिति मधुमन्तम् अक्रन्नित्यक्रन् तस्यागत्य आगत्य सुमनाः आगत्येत्यागत्य सुमनाः ऋष्व सुमना इति सुमनाः ऋष्व पाहि पाहि प्रजानन् प्रजानन् विद्वान् प्रजानन्निति प्रजानन् विद्वान् पथ्याः पथ्या अनो अनुस्वाह स्वा इति स्वाहा यां आभाजः आभाजः अभाजो मरुताः मरुता इन्द्र इन्द्र सोमे सोमे ये त्वाम् त्वामवर्धन् अवर्धन् अभावन् अभावन् गणः गणस्ते तजितिः ते तेभिरेतम् एतम् सदोषाः सदोषा वावशानः सदोषा इति सदोषाः वावशानो अग्नेः अग्नेः पिब पिब जिह्वया जिह्वया सोमम् सोमहमिन्द्र इन्द्रेति इन्द्र इन्द्र पिब पिब स्वधया स्वधया चित् चित्सुरस्य सुरस्याग्नेः अग्नेर्वा वा पाहि पाहि जिह्वया जिह्वया यजत्र यजत्रेति यजत्र अध्वर्योर्वा वा प्रजातम् प्रजातम् शक्र प्रजातमिति प्रजातम् शक्रहस्तात् हस्ताद्धोतुः होतुर्वा वा यज्ञम् यज्ञम् हविषाः हविषो जुषस्व जुषस्वेति जुषस्व शुनम् होवेम मघवानमिन्द्रमस्मिन् भरे नदामम् वाजासातु शृण्वन्तामग्रमोतये समत्स्वघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् इमामूषु ॐ यत्यों सुप्रभृतिम् प्रभृतिम् सातये प्रभृतिमिति प्रभृतिम् सातये धाः धाः शश्वच्छश्वत् शश्वच्छश्वदूतिभिः शश्वच्छश्वदिति शश्वात् शश्वत् ऊतिभिर्यातः मानः ऊतिभिरित्यूतिभिः यादामान इति यादामानः सुते सुते वावृधे सुते सुत इति सुते सुते वावृधे वर्धानेभिः ववृध इति ववृधे वर्धानेभिर्यः यः कर्माभिः कर्माभिर्महद्भिः कर्माभिरिति कर्मभिः महद्भिः सुश्रुतः महद्भिरिति महद्भिः सुश्रुतो भूत् सुश्रुत इति सुश्रुतः भूदिति भूत् इन्द्राय सोमाः सोमाः प्रतिभाः प्रतिभो विदानाः प्रतिभजति प्रतिभाः विदाना ऋभुः ऋभुर्येभिः येभिर्वृषापर्वा वृषापर्वा विहायाः वृषापर्वेति वृषपर्वा विहाया इति विहायाः प्रजंयमानान् प्रति प्रजंयमानानिति प्रयंयमानान् प्रतिशु सुगृभाय गृभायेन्द्र इन्द्र पिब पिब वृषाधूतस्य वृषाधूतस्य वृष्णाः वृषाधूतस्येति वृषाधूतस्य वृष्ण इति वृष्णाः पिबा वर्धस्व वर्धस्व तव तव घा घा सुतासाः सुतास इन्द्र इन्द्र सोमा आसः सोमा आसः प्रथमाः प्रथमा उत उते मे इम इति मे यथा पीपः अपीपः पूर्व्यान् पूर्व्यान् इन्द्र इन्द्र सोमान् सोमान् एव एवापाहि पाहि पन्याः पन्यो अद्य अद्या नवीजान् नवीजानिति नवीजान् महान् अमत्रः अमत्रो वृजने वृजने विरप्षि विरप्ष्यो उग्रम् विरप्षीति विरप्षि उग्रम् शवाः शवः पत्यते पत्यते धृष्णो धृष्णोजाः ओजयत्योजाः नाह अहः विव्याच विव्याच पृथिवी पृथिवी चना चनैनम् एनं यत् यत्सोमा आसः सोमा आसो हर्यश्वम् हर्यश्वममन्दन् हर्यश्वमिति हरि अश्वम् अमन्दन्नित्यमन्दन् महान् उग्रः उग्रो वा आवृधे वावृधे वीर्याय ववृध इति ववृधे वीर्याय समाचक्रे समाचक्रे वृषभः समाचक्रयति सम् आचक्रे वृषभः काव्येन काव्येनेति काव्येन इन्द्रो भगाः भगो वाजताः वाजता अस्य। वाचता इति वाचताः। अस्य गावाः गावः प्रजा आयन्ते जायन्ते दक्षिणाः दक्षिणा अस्य पूर्वीः पूर्वीरिति पूर्वीः। प्रयत् यत् सिन्धावः सिन्धावः प्रसवम् प्रसवं यथा प्रसवमिति प्रसवम् यथा आजन्नापाः आपः समुद्रम् समुद्रम् रथ्ये एव जग्मुः रथ्ये एवेति रथ्या इव जग्मुरिति जग्मुः। अतश्चित् चेन्द्राः इन्द्रः सदासः सदासो परीजान् परीजान् यत् यदि ईं सोमाः सोमः प्रणते दुग्धः दुग्धो अंशुः अंशुरित्यंशुः समुद्रेण सिन्धावः सिन्धवो यादमानाः यादमाना इन्द्राय सोमम् सोमम् सुषूतम् भरन्तः सुषूतमिति सुषूतम् भरन्त इति भरन्तः। अंशम् दोहन्ति हस्तिनाः हस्तिनो भरित्रैः भरित्रैर्मध्वाः मध्वः पुनन्ति धाराया पवित्रैः पवित्रैरिति पवित्रैः। ह्रदा इव कुक्षजाः ह्रदा इवेति ह्रदाः इव कुक्षजः सोमधानाः सोमधाना इति सोमधानाः। समीः विव्याच ईमिति विव्याच सवना पुरूणीति पुरूणि। अन्नायत् यदिन्द्राः इन्द्रः प्रथमा व्याश आश वृत्रम् जघन्वान् अवृणीत सोममिति सोमम्। आतु तु भार परमाकीः माकीरेतत् एतत् परिष्ठात् स्थात् विद्मा हि हित्वा त्वा पशुपतिम् पशूनाम् पशुपतिमिति पशुपतिम् वसूनामिति वसूनाम्। इन्द्रयत् यत्ते ते माहीनम् दत्रमस्ति अस्मभ्यम् तद्धर्यश्व हर्यश्वेति हरि अश्व प्रयन्धि यन्धीति यन्धि। अस्मे अस्मे इत्यस्मे प्रयन्धि यन्धि मघवन् मघवन् ऋषिन् इन्द्र राजो विश्ववारस्य भूरेः विश्ववारस्येति विश्ववारस्य भूरेरिति भूरेः। अस्मे शतम् अस्मेरित्यस्मे शतम् शरदाः शरदो जीवसे धाः धा अस्मे वीरान् अस्मेरित्यस्मे वीरान् शश्वात इन्द्र क्षिप्रिण्डिते क्षिप्रिण्। शृणं होमे मघवानमिन्द्रामस्मिन् भरे ददामं सारो शृण्वन्तमुग्रमोदरे समत्सुघ्नन्तम् वृत्राणि सञ्चिबन्धनानाम् वार्त्राहत्या शवासे वार्त्राहत्यायेति वार्त्राहत्याय शवासे पृतनासाह्याय च पृतनासह्यायेति पृतनासह्याय चेति च इन्द्रत्वा त्वा आवर्तयामसि वर्तयामसीति वर्तयामसि। अर्वाचीनं सुते ते मनाः मना उत चक्षुः शतक्रतो इति शतक्रतो। इन्द्रा कृण्वन्तो वाघताः वाघत इति वाघताः नामानि ते शतक्रतो विश्वाभिः शतक्रतो इति शतक्रतो विश्वाभिर्गीर्भिः गीर्भिरीमहे गीर्भिरिति गीर्भिः ईमह इति ईमहे। इन्द्र अभिमातिसाह्ये अभिमातिसह्यजित्याभिमाति सह्ये पुरस्तुतस्य धामाभिः पुरस्तुतस्येति पुरस्तुतस्य धामाभिः शतेन धामाभिरिति धामाभिः शतेन महजामसीति महजामसि। इन्द्रस्य चर्षणीधृताः चर्षणिधृत इति चर्षणिधृताः। इन्द्रम् वृत्राय हन्तावे पुरुहूतमिति पुरुहूतम् उपब्रुवे ब्रुव इति ब्रुवे। भरे एष वाचः सातजे इति वाचः सातजे। वाजे एष सासहिः। सासहिर्भाव सदहिरिति सदहिः भवत्वाम् त्वामीमहे ईमहे शतक्रतो शतक्रतो इति शतक्रतो इन्द्र वृत्राय वृत्राय हन्तावे हन्ताव इति हन्तावे द्युम्नेषु पृतनाज्ये पृत्सुतोर्षु पृत्सुतोर्षु श्रवस्सु च श्रवस्विति श्रवाःसु चेति च इन्द्र साक्ष्वाभिमा आदिशो अभिमा आदिष्वित्यभि मा आदिशो शुष्पिन्तः पन्नः शुष्पिन्तापमिति शुष्पिन्नतापम् न ऊतजे द्युम्निनम् पाहि पाहि जागृविमिति जागृविम् इन्द्र सोमम् शतक्रतो इति शतक्रतो इन्द्रियाणि शतक्रतो या शतक्रतो इति शतक्रतो या ते जनेषु पञ्चस्विति पञ्चसु इन्द्र तानि ते आवृणे वृण इति वृणे अगन्निन्द्र इन्द्रश्रवाः श्रवो बृहद्युम्नम् दाधिष्व दुस्तरमिति दुस्तरम् उत्ते ते शुष्मम् तिरामसीति तिरामसि अर्वावतो नः अर्वावत इत्यर्वावताः न आगाहि गह्यथो अथो शक्र अथो इत्यथो शक्रपरावताः परावतजिते परावताः पुलोकः ॐ यत्यो लोको यः यस्ते ते अद्रिवः अद्रिव इन्द्र अद्रिवयत्यद्रिवः इन्द्रेह इह तताः तत आगाहि गहीति गहि अभितष्टे एव दीधया तष्टे वेद तष्टा इव दीधया मनीषामत्याः अत्यो न वाजी सुधुराः सुधुरो जिहानः सुधुर इति सुधुराः जिहान इति जिहानः अभिप्रियाणि मर्मृषत् पराणि कवीन् इच्छामि सन्दृशे सुमेधाः सन्दृश इति सन्दृशे सुमेधा इति सुमेधाः इनोत उत पृच्छ जनीम कवीनां मनोधृतः सुगताः मनोधृतजिते मनः धृताः सुगतस्तक्षत सुगतजिते सुगताः तक्षतद्याम् द्यामिति द्याम् इमा ऊते ऊङ्गित्यो ते प्रण्याः ओवर्धमानाः प्रण्या इति प्राण्याः वर्धमाना मनोवाता अध मनोवाता इति मनाः वाताः अधनो धर्माणि मन्निरिग्मन् निषे सीमित इरत्र अत्र गुह्या तथा आहताः तथा आना उत क्षत्राय रोदासी इति रोदासी सवन्दन् अन्दन्नित्यन्दन् सम्मात्राभिर्ममिरे येमुः येमुरुर्वी उर्वी अन्तः उर्वी युर्वे अन्तर्मही मही समृते मही इति मही समृते धायासे समृते इति संवृते धायासे धुः धुरुतिधुः आतिष्ठन्तं परि आतिष्ठन्तमित्यातिष्ठन्तं परि विश्वे अभूषन् श्रियाः श्रियो वसानश्चरति चरति स्वरोचिः स्वरोचरिति स्वरोचिः महत्तत् तद्दृष्टाः वृष्णो असुरस्य नाम विश्वरूपः विश्वरूपो अमृतानि विश्वरूपयते विश्वरूपः अमृतानि तस्थौ तस्थामिति तस्थौ असूतपूर्वाः पूर्वो वृषभो ज्यायानिमाः इमा अस्य श्रुधाः सन्ति पूर्वीरिति पूर्वीः दिवो नपाता विदथस्य धीभिः क्षत्रं राजाना प्रतिवाह। प्रतिवो दधाथे प्रतिवयते प्रादिवाः दधाथे इति दधाथे। त्रीणि राजाना विदथे पुरोणि परि विश्वानि भूषतः सदांसि। अपश्यमत्र अत्र मनसा जगन्वान् व्रते गन्धर्वान् अपि वायुकेशान् वायुकेशान्। तदित् इन्नो वस्य अस्य वृषभस्य धेनोराणामाभिः आनामाभिः नामाभिर्ममिरे नामाभिरिति नामाभिः ममिरे सक्म्यं गोः गोरिति गोः अन्यदन्यद सूर्यम् अन्यदन्यदित्यन्यद् अन्यद् असुर्या अम्बसानाः वसानानि निमाजिनाः माजिनो ममिरे रूपमस्मिन् अस्मिन्नित्यस्मिन्। तदिन्वस्य सवितुर्नकेः नकिर्मे मे हिरण्यये ममतिम् अमतिं यामशिश्रेत् अरिश्रेरित्यरिश्रेत्। आसुष्टुते सुष्टुते रोदासि सुस्तुते ते सुस्तुते रोदासि विश्वमिन्वे रोदासि इति रोदासि विश्वमिन्वे अपि इव विश्वमिन्वे इति विश्वम् इन्वे अपि इव योषा अपि वेत्यपि इव योषा जनिमानि वव्र इति वव्रे। युवं प्रत्नस्य साधतो महः महो यद्दैवी स्वस्तिः परि नः स्यातमिति स्यातम्। गोपाजिह्वस्य तस्थुषो विरूपा विश्वे विरूपेति विरूपा विश्वे पश्यन्ति माजिनः कृतानीति कृतानि शुनम्भो वेम भगवानमिन्द्रामस्मिन् भरे ततामम्बाजः साधु शृण्वन्तामग्रमोतले समत्सुघ्नन्तम् वृत्राणि सञ्चिदन्धनानाम् इन्द्रं मतिर्हृतः आवच्यमाना वच्यमानाच्छ अच्छापतिं पतिं स्तोमः दष्टा जिगाति स्तोमः दष्टेति स्तोमः दष्टा जिगातीति जिगाति। या जागृभिर्विदथे शस्यमाना शस्यमानेन्द्र इन्द्र यत्ते ते जायाते विद्धि तस्येति तस्य दिवश्चित् चिदा पूर्व्या जायमाना विजागृभिः जागृभिर्विदथे शस्यमाना शस्यमानेति शस्यमाना भद्रा वस्त्राण्यर्जुना अर्जुना वसाना सा सेयम् इयमस्मे अस्मे सा नदा अस्मे इत्यस्मे सनदा पित्र्या सनजेति सनजा पित्र्याधीः धीरिति धीः। यमाचीत् शिरत्र यमसो नः सूत यमसोरिति यमसोः असोत जिह्वाया अग्रम् पतताहि आहि यस्थात् अस्थादित्यस्थात् वपुंसि जाता मिथुना सा चेते सचेते तमोहना सचेते इति सचेते तमोहना तपूषः तमोहनेति तमहना तपूषो बुद्धे एते त्या ईत नकीरेषाम् येषाम् निन्दिता मर्त्येषु ये अस्माकम् पितरो गोषु योधा इति योधाः इन्द्र एषाम् तृंहिता माहीनावानुत् माहीनवानिति माहीनवान् उद्गोत्राणि ससृजे दंसनाहवानिति दंसनाहवान् सखा आह हयत्र यत्र सखेभिर्नवग्वैः सखेभिर्दसखिभिः नवग्वैरभिज्ञो नवग्वैरिति नवग्वैः। अभिक्त्वा सत्त्वाभिः अभिक्मित्याभिज्ञो आसत्त्वाभिः सत्त्वाभिर्गाः सत्त्वाभिरिति सत्त्वाभिः गा अनुग्मन् अनुग्मन्नित्यानुग्मन् सत्यं तत् तदिन्द्राः इन्द्रो दशभिः दशभिर्दशग्वैः दशभिरिति दशभिः दशग्वैः सूर्यम् दशग्वैरिति दशग्वैः सूर्यम् विवेद विवेद तमासि तमासि क्षियन्तम् क्षियन्तमिति क्षियन्तम् इन्द्रो मधु मधु सम्भृतम् सम्भृतमुस्रियायाम् सम्भृतमिति सम्भृतम् उस्रियायाम् पद्वत् पद्वद्भिः वेद पद्वदिति पद्वत् विवेद शफवत् शफवन्नमे शफवदिति शफवत् नमे गोः गोरिति गोः गुहाहितं गुह्यं गूढमप्सु हस्ते दधे दधे दक्षिणे दक्षिणे दक्षिणावान् दक्षिणवानिति दक्षिणवान् ज्योतिर्वृणीत वृणीत तमासः तमासो विजानन् विजानन्नारे विजानन्निति विजानन् आरे स्याम स्याम दुरितात् दुरितादभीके दुरितादिति दुहितात् अभीकयत्यभीके इमा गिराः गिरः सोमपाः सोमपाः सोमवृद्धा सोमपा इति सोमपाः सोमवृद्ध जुषस्व सोमवृद्धेति सोमवृद्ध जुषस्वेन्द्र इन्द्रपुरुतमस्य पुरुतमस्य कारोः पुरुतमस्येति पुरुतमस्य कारोरिति कारोः ज्योतिर्यज्ञाय यज्ञाय रोदसी रोदसी अनो रोदसी इति रोदसी अनुष्यात् स्यादारे आरे स्याम स्याम दुरितस्य दुरितस्य भूरेः दुरितस्येति दुहितस्य भूरेरिति भूरेः भूरीचित् चिद्धि हि तुजतः तुजतो मर्त्यस्य मर्त्यस्य सुपारासाः सुपारासो वसवः सुपारासजिति सुपारासाः वसवो बर्हण आवत् बर्हण आवदिति बर्हण आवत् शुनं हुवेम मघवानमिन्द्रामस्मिन् भरे नृतामं पादसादौ शृण्वन्तामग्रमूतले समत्सुघ्नन्तम् वृत्राणि सञ्जितन्धनानाम्। हरिः ॐ। इति तृतीयाष्टके द्वितीयोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.